यद्यदा यद्यदा चरति यद्यदा चरति श्रेष्ठ श्रेष्ठस् श्रेष्ठस् यद्यदा चरति श्रेष्ठस् तत्त देवे तत्तदेवे तरो जनः तरो जनः तत्तदेवे तरो जनः सयत् प्रमाणं सयत् प्रमाणं कुरुते सयत् प्रमाणं कुरुते लोकस् तदनु लोकस्तदनु वर्तते लोकस्तदनु वर्तते न मे पार्थास्ति पार्थास्ति न मे पार्थास्ति कर्तव्यं न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु त्रिषु लोकेषु किंचन किंचन किंवा इकडे बघा किंचन किंचन फरक आहे का नाही किंचन किंचन त्रिषु लोकेषु किंचन नानवाप्त नानवाप्त मवाप्तव्यं नानवाप्त मवाप्तव्यं नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि कर्मणि वर्त एव च कर्मणि यदि ह्यहं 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 यदि ह्यहं यदि ह्यहं न वर्तेयं यदि ह्यहं ह्यहं यदि ह्यहं न वर्तेयं न वर्तेयं यदि ह्यहं न वर्तेयं यदि
जातु कर्मण्य जातु कर्मण्य तन्द्रितः जातु कर्मण्य तन्द्रितः जातु कर्मण्य तन्द्रितः मम वर्त्मा मम वर्त्मा नुवर्तन्ते नुवर्तन्ते मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः मनुष्या पार्थ सर्वशः उत्सीदे उत्सीदे यूरी में लोका उत्सीदे यूरी में लोका न कुर्याम कर्म चेदहं कर्म चेदहं न कुर्याम कर्म चेदहं संकरस्य च कर्ता स्यात् संकरस्य च कर्ता स्यात् मुपहन्या इमाः प्रजाः मुपहन्यामिमा प्रजाः